अयि संस्कृत सेवा परायणाः श्रोतारः, संस्कृत साप्ताहिक्याः अंकेऽस्मिन् भवतां समेषां हार्दिकं स्वागतम्, अभिनन्दनं च। आकाशवाण्याः संस्कृत श्रव्य पत्रिकायाः नूतनमङ्कमेतम् आदाय उपस्थितोऽस्मि अहं दिव्यानन्द झा। सुधीः श्रोतारः, जानीमो वयं यत् सुभाषितानि भवन्ति मनुजेभ्यः अतितरां प्रेरणा प्रदानि। तर्हि शृणुमस्तावत् सुभाषितमेकम्। तच्च सुमधुरेण स्वरेण प्रस्तौति अस्माकं सहयोगिनी साधना शर्मा। अज्ञश्चाश्रद्धधानश्च संशयात्मा विनश्यति, नायं लोकोऽस्ति न परो न सुखं संशयात्मनः। अर्थात अज्ञानी, श्रद्धा रहित और संशय युक्त पुरुष नष्ट हो जाता है। संशयी पुरुष के लिए न इस लोक में और न ही परलोक में सुख है। प्रियः श्रोतारः, सम्प्रति सरामः प्रसंग प्रभागं प्रति, यत्र अद्य लयतालपूर्वकं विन्ध्येश्वरी स्तोत्रं प्रस्तौति मम सहयोगिनी रिंकू जोशी। निशुम्भ शुम्भ मर्दिनी प्रचंड मुंड खंडिनी, वने रणे प्रकाशिनी भजामि विंध्यवासिनी, त्रिशूल मुंड धारिणी धराविघात हारिणी, गृहे गृहे निवासिनी भजामि विंध्यवासिनी, दरिद्र दुःख हारिणीं सदा विभूतिकारिणी, वियोग शोक हारिणीं भजामि विंध्यवासिनी, लसत्सुलालिलोचनं लता सदम्बर प्रदाम्, कपालशूलधारिणीं भजामि विन्ध्यवासिनी, करौ मुदा गदाधरा शिवा शिवं प्रदायिनी, वरावराननं शुभां भजामि विन्ध्यवासिनी, ऋषीन्द्रजामिनी प्रदं त्रिधा स्वरूपधारिणी, जले थले निवासिनीं भजामि विन्ध्यवासिनी, विशिष्ट सृष्टिकारिणीं विशाल रूपधारिणी, महोदरे विलासिनीं भजामि विन्ध्यवासिनी, पुरन्दरादिसेवितां मुरादिवंशखण्डितां, विशुद्धबुद्धिकारिणीं भजामि विन्ध्यवासिनी, भजामि विन्ध्यवासिनी, भजामि विन्ध्यवासिनी। अहो भावभरितं स्तवनम्। अयि जागरूकाः श्रोतारः, जागतिकघटनाः ज्ञातुं सम्प्रति चलामः वार्ता प्रभागं प्रति। अद्य साप्ताहिक वैश्विक वार्ताः प्रस्तौति निधि झा। प्रधानमन्त्री नरेन्द्र मोदी तमिलनाडु राज्यस्य कोयम्बतूर नगरे 9 कोटि कृषकाणां कृते 18,000 कोटि रूप्यकाणां 21तमं प्रधानमन्त्री कृषक सम्मानन धनराशि खण्डस्य विमोचनं कृतवान्। जेडीयू इति संयुक्त जनतादलस्य प्रमुखः श्री नीतीश कुमारः 10मवारं बिहारस्य मुख्यमन्त्रित्वेन शपथं ग्रहीष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः छत्तीसगढ़, तेलंगाना, आन्ध्रप्रदेश राज्यानां 3 दिवसीय यात्रायां वर्तते। भारतस्य अन्ताराष्ट्रिय चलच्चित्र महोत्सवस्य IFFI 2025 इत्यस्य 56तमं संस्करणं गोवा नगरे आरभ्यते। विदेशमन्त्री डॉक्टर एस जयशंकरः सबलं प्रतिपादितवान् यत् आतङ्कवाद विरुद्धं स्वनागरिकाणां रक्षणं भारतस्य सिद्धः अधिकारः अस्ति इति। बिहार राज्ये
एनडीए घटक दलस्य नवनिर्वाचित विधायकानां संगोष्ठी पटनानगरे समभवत्। सूचना प्रसारण मन्त्रालयेन लालकिला इति रक्तदुर्ग कारविस्फोटस्य घटनायाः सम्बद्धानां संवेदनशील सामग्रीणां दूरप्रसारणस्य विषये सर्वेभ्यः दूरदर्शन माध्यमेभ्यः परामर्शः प्रकाशितः। विद्युदीय तथा सूचना प्रौद्योगिकी मंत्री श्री अश्विनी वैष्णवः नवदिल्ल्यां विद्युदीय घटक निर्माण योजनायाः कृते द्वितीय मुद्राखण्डस्य घोषणां कृतवान्। बांग्लादेशस्य पदच्युत प्रधानमन्त्री शेख हसीना तथा पूर्व गृहमन्त्री असदुज्जमा खान कमाल इत्यनयोः द्वयोः कृते तद्देशस्य अन्ताराष्ट्रिय आपराधिक न्यायालयेन मानवताविरुद्धम् अपराधानां कृते मृत्युदण्डः श्रावितः। धन्यवादः। अयि मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते सम्पूर्णानन्द संस्कृत विश्वविद्यालये सहायकाचार्याः डॉक्टर रविशंकर पाण्डेय महाभागाः। सम्प्रति अस्मदीय सहयोगिना पुनीत त्रिपाठिना साधितेन संवादमाध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति डॉक्टर पाण्डेय महाभागानां विचारान्। नमो नमः। अद्य आकाशवाण्यां संस्कृत साप्ताहिक्याः ज्ञान विज्ञान प्रभागे सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य सहायकाचार्याणां डॉक्टर रविशंकर पाण्डेय महोदयानां स्वागतं करोमि। अहं पुनीत त्रिपाठी। महोदयः, तावत् प्रथमः प्रश्नः यत् अद्यतनकाले संस्कृतस्य अध्ययनं कथम् उपयोगी भवति? नमो नमः। अत्र भवत्याः अपि स्वागतमस्ति। निश्चयेन संस्कृत भाषा इदानीमपि महती उपयोगिनी वर्तते। संस्कृत भाषा केवल भाषा नास्ति, संस्कृत भाषा स्वतंत्र रूपेण विषयः अस्ति। विषयत्वेन इयं भाषा विशेष उपयोगिनी वर्तते। यथा गणितस्य यदि विस्तृतं ज्ञानं कर्तुम् अहं वाञ्छामि तदा संस्कृतस्य उपयोगिता अस्ति। वैदिक गणितस्य ज्ञानं संस्कृतं विना भवितुं नार्हति। स्वास्थ्य क्षेत्रे अपि एकः उत्तमः वैद्यः तदेव भवति यदा संस्कृतं जानाति। अतः स्वास्थ्य क्षेत्रे अपि संस्कृतस्य उपयोगिता वर्तते। योगः वैश्विकः जातः। योगस्य मूलभूतं ज्ञानं संस्कृते निहितं वर्तते। अस्माकं सनातन संस्काराः वर्तन्ते। तेषां सर्वेषां सनातन संस्काराणां सम्पादनाय संस्कृतस्य ज्ञानम् आवश्यकम् अस्ति। अनुसन्धान क्षेत्रेपि संस्कृतस्य ज्ञानम् आवश्यकम् अस्ति। अहं पश्यामि बहुषु IIT क्षेत्रे वैज्ञानिकाः वर्तन्ते। ते इदानीं संस्कृतं पठन्ति। ते जानन्ति यत् विदुनीतिम् आश्रित्य यदि अनुसन्धानं भवति तदा नूतनता आगमिष्यति। गणितम् आश्रित्य अनुसन्धानं भवति तदा नूतनता आगमिष्यति। भाषा विज्ञान क्षेत्रे अपि संस्कृतस्य ज्ञानस्य आवश्यकता अस्ति। एवं कृत्वा बहुषु क्षेत्रेषु संस्कृतस्य ज्ञानम् आवश्यकम् अस्ति। मान्यवर, संस्कृताध्ययनेन छात्राणां कृते काः वृत्त्यवसराः सम्भवन्ति? कृपया प्रतिपादयन्तु। छात्राणां कृते अपि इदानीं जीविका क्षेत्रे विशेषरूपेण विशेष विस्तारः दृश्यते। संस्कृत छात्राणां शिक्षा मंदिरेषु प्रवेशः तु अस्त्येव। तत्र विश्वविद्यालयेषु, महाविद्यालयेषु, प्राथमिक विद्यालयेषु ते अध्यापकाः भवन्ति इति वृत्तेः महत्वपूर्णः मार्गः अस्ति। तथा च प्रवचन क्षेत्रे अपि संस्कृत छात्राणां कृते अवसरः वर्तते। प्रायः भारते एव नैव समग्रे विश्वे इदानीं नूतनानि मन्दिराणि निर्मीयन्ते। तत्र संस्कृतस्य एव छात्राः अर्चकाः भवन्ति। अयं तु महान् अवसरः अस्ति छात्राणां कृते। प्रायः गृहेषु
अपि संस्कृतज्ञाः कर्मकाण्डं कुर्वन्ति। प्रशासनिक सेवा क्षेत्रे अपि संस्कृतज्ञानां कृते इदानीम् अवसरः अस्ति। पत्र पत्रिका लेखने अपि संस्कृतज्ञानां पूर्वमपि अवसरः आसीत्, इदानीमपि तथैव अवसरः वर्तते। पत्रिका क्षेत्रे अपि अवसरः अस्ति, अनुवादक रूपेणापि अवसरः दृश्यते। कोश निर्माणे अपि संस्कृतज्ञानां महती भूमिका अस्ति। यदि कश्चित् संस्कृतज्ञः अस्ति सः राष्ट्रसेवां कर्तुम् इच्छति तदा सेना मध्ये धर्मगुरु पदे अपि तेषां नियुक्तिः भवति। एवं आयुर्वेदस्य क्षेत्रे तु विशेष तेषाम् आवश्यकता अस्ति। अतः स्वास्थ्य क्षेत्रे अपि संस्कृतज्ञानां, योग क्षेत्रे अपि संस्कृतज्ञानां विशेष अवसरः वर्तते। मान्य महोदय, विदेशेषु संस्कृताध्ययनाध्यापनस्य स्थितिः का अस्ति? भारतीय विद्यार्थिभ्यः तत्र कथम अवसराः लभ्यन्ते? अत्र प्रश्नद्वयम् अस्ति। एकः प्रश्नः अस्ति विदेशे संस्कृतस्य का स्थितिः। वस्तुतः विदेशेषु संस्कृतस्य अतीव उत्तमा स्थितिः वर्तते। बहुषु देशेषु विश्वविद्यालयाः आधुनिकाः वर्तन्ते। तेषु आधुनिक विश्वविद्यालयेषु संस्कृत विभागः स्वतन्त्ररूपेण अस्ति। तत्र अध्यापकाः वर्तन्ते, ते पाठयन्ति, अनुसन्धान कार्याणि अपि भवन्ति। भाषा विज्ञान क्षेत्रे तु विस्तृतं कार्यं भवति। विशेष रूपेण पाणिनेः व्याकरणम् आश्रित्य विशेष रूपेण अध्ययनम् अध्यापनं भवति। द्वितीयः प्रश्नः अस्ति यत् संस्कृत छात्राणां कृते विदेशे कीदृशः अवसरः। तत्र बहवः अवसराः विदेशे अपि वर्तन्ते। यथा विदेशे ऑक्सफोर्ड विश्वविद्यालये संस्कृत विभागः, स्वास विश्वविद्यालये लंदन मध्ये संस्कृत विभागः अस्ति। जर्मन देशे अपि हम्बर्ग विश्वविद्यालयः, तत्रापि संस्कृत विभागः। इटली मध्ये पोलोगना विश्वविद्यालयः, रोम विश्वविद्यालयः तथा कैम्ब्रिज एकः विश्वविद्यालयः अस्ति। पोलैंड मध्ये वसाव विश्वविद्यालय एवं बहुषु विश्वविद्यालयेषु स्वतंत्र संस्कृत विभागः अस्ति। तत्र अध्यापनस्य कृते अपि अवसरः अस्ति। विदेशे प्रायः हिंदू मन्दिराणि वर्तन्ते। तत्र अर्चक रूपेण बहवः छात्राः कार्यं कुर्वन्ति। एवं अस्माकं विभागस्य एकः छात्रः वैदेशिकः एव अस्ति। विशेष रूपेण कनाडा इति मध्ये ब्राम्पटन त्रिवेणी मन्दिरम् अस्ति। तस्य मन्दिरस्य प्रधान अर्चकः प्रवचनमपि सः करोति। एवं कृत्वा संस्कृतस्य छात्राणां विदेशे विशेष अवसराः वर्तन्ते। अस्तु महोदयः, भवता साक्षात्काराय प्रकल्पिताय निजसमयाय भवते धन्यता वचांसि समर्पयाम्यहं पुनीत त्रिपाठी। आकाशवाणी पक्षतः नमो नमः, धन्यवादः। आकाशवाणी अपि संस्कृतं प्रति बहु चिन्तयति। अतः अहं पुनः आकाशवाण्याः कृते धन्यवादं समर्पयामि। नमो नमः। आचार्याणां डॉक्टर रविशंकर पाण्डेय महाभागानां वचनानि श्रुत्वा जाताः वयं नितरां प्रेरिताः। अयि संस्कृतप्रेमिणः, आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी गणेश हेगडे। राष्ट्रपतिः द्रौपदी मुर्मुः राष्ट्रपतिभवने नवम्बर् मासस्य 29 दिनाङ्के दक्षिणाम्नाय शृङ्गेरी शारदापीठस्य जगद्गुरु शङ्कराचार्य श्री विधुशेखर भारती सन्निधानस्य स्वागतं कृतवती। राष्ट्रपतिना महास्वामिभिः सह संवादः कृतः, अथ तैः शुभकामनाः च प्राप्ताः। केन्द्रीय संस्कृत विश्वविद्यालयस्य अथ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य तत्त्वावधाने श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये 23 दिनाङ्के भानुवासरे गुरुनमस्या इति संस्कृत संस्कृति सम्बद्धः कार्यक्रमः भविष्यति। अस्मिन् अवसरे कर्णाटकस्य शृङ्गेरी जगद्गुरु शङ्कराचार्याः
श्री विधुशेखर भारती महास्वामिनः सभायाः शोभां वर्धयिष्यन्ति। अस्मिन् अवसरे केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर श्रीनिवास वरखेडी महाभागाः, अथ श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर मुरली मनोहर पाठकवर्याः, अथ अन्ये च संस्कृतानुरागिणः उपस्थिताः भविष्यन्ति। केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठद्वारा दक्षिणायन सत्र सम्बद्ध पाठ्यक्रमाणां सत्रान्त परीक्षाः आगामी जनवरी मासे आयोजयिष्यन्ते। अयि रसिकाः श्रोतारः, जानीमो वयं यत् बालाः कथासु गीतेषु च भवन्ति कियन्तः रुचिमन्तः। तर्हि आगच्छन्तु एहि शृणुमः बालमनोवल्लरी प्रभागे रुचिकरां कथामेकाम्। ताञ्च रुचिकरशैल्या प्रस्तौति सुषमा कुमारी। बालाः, अद्य वयं बालमनोवल्लर्याम् एकां कथां शृणुमः। कथायाः शीर्षकः विश्वबन्धुत्वम्। उत्सवे, व्यसने, दुर्भिक्षे, राष्ट्रविप्लवे, दैनन्दिनव्यवहारे च यः सहायतां करोति सः बन्धुः भवति। यदि विश्वे सर्वत्र एतादृशः भावः भवेत् तदा विश्वबन्धुत्वं सम्भवति। परन्तु अधुना निखिले संसारे कलहस्य, अशान्तेः च वातावरणमस्ति। मानवाः परस्परं न विश्वसन्ति। ते परस्य कष्टं स्वकीयं कष्टं न गणयन्ति। अपि च समर्थाः देशाः असमर्थान् देशान् प्रति उपेक्षाभावं प्रदर्शयन्ति। तेषाम् उपरि स्वकीयं प्रभुत्वं स्थापयन्ति। संसारे सर्वत्र विद्वेषस्य, शत्रुतायाः, हिंसायाः च भावना दृश्यते। देशानां विकासः अपि अवरुद्धः भवति। अतः विश्वस्य कल्याणाय एतादृशी भावना भवेत्। अयं निजः परो वेति गणना लघुचेतसाम्, उदारचरितानां तु वसुधैव कुटुम्बकम्। श्रुतः अस्माभिः ज्ञानवर्धिनी कथा। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगी ललितमोहन तिवारी प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिंदी पंजाबी भाषात्रय संगमम्। प्रथमं वाक्यमस्ति, मिल्खा सिंह भारतस्य विख्यातः धावकः फ्लाइंग सिख इति नाम्ना प्रसिद्धः आसीत्। मिल्खा सिंह भारत के प्रसिद्ध धावक और फ्लाइंग सिख के नाम से जाने जाते थे। पंजाबी भाषा में मिल्खा सिंह भारत दे मशहूर तावक नेते ऊना नु फ्लाइंग सिख दे नाम नाल जानिया जांदा है। द्वितीयं वाक्यमस्ति, तेन एशियाई क्रीडासु कॉमनवेल्थ क्रीडासु च स्वर्ण पदकानि प्राप्तानि। उन्होंने एशियाई खेलों और कॉमनवेल्थ खेलों में स्वर्ण पदक जीते थे। पंजाबी भाषा में उन्होंने एशियाई ते कॉमनवेल्थ खेलों च स्वर्ण पदक जीते ने। तृतीयं वाक्यमस्ति, तस्य जीवनं युवभ्यः प्रेरणास्वरूपं परिश्रमस्य अद्भुतम् उदाहरणं च अस्ति। उनका जीवन युवाओं के लिए प्रेरणा और परिश्रम का अद्भुत उदाहरण है। पंजाबी भाषा में उनादा जीवन युवावालयी प्रेरणाते परिश्रमदा प्रतीक है। चतुर्थं वाक्यमस्ति, तस्य जीवनाधारेण निर्मितेन चलचित्रेण भाग मिल्खा भाग इत्यनेन युवभ्यः नूतना प्रेरणा प्रदत्ता। मिल्खा सिंह के जीवन पर बनी फिल्म भाग मिल्खा भाग ने युवाओं को नई प्रेरणा दी। पंजाबी भाषा में उनादे जीवनते बनी फिल्म भाग मिल्खा भाग नौजवानालयी प्रेरणा है। प्रियाः श्रोतारः, भवद्भिः सह संवादप्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्ना। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृतसाप्ताहिकीति कार्यक्रमविषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति nsdsanskrit@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्।